हरि ओम। विष्णु जी। मालिकस्य ध्वनिं किञ्चित् न्यूनं करोतु विष्णु जी। विष्णुजी गतवान् आगतवान्। हरि ओम। श्रूयते भवता ध्वनि वदतु। देववाणीं वेदवाणीं मातरं वन्दामहे। मातरं वन्दामहे। सादरं नमस्काराः। उत्तरप्रदेश संस्कृत संस्थानं निरन्तरं निखिले अपि उत्तरप्रदेशे संस्कृतस्य ध्वजं समुन्नेतुं विविधाः योजनाः सञ्चालयति। तासु अन्यतमा काचित् विशिष्टा ऑनलाइन प्रशिक्षण पाठ्यक्रम निर्माण योजना तस्याः एव अंतर्गतानां मयिमासीय कक्षाणां माध्यमेन आयोज्यते बौद्धिक सत्रम् इदं। सत्रेऽस्मिन् भवतीनां च हार्दं स्वागतम् अभिनन्दनम्। अद्य अस्माकं सौभाग्यं वर्तते यत् संस्कृतस्य परम विद्वांसः अस्मन् मध्ये समागताः सन्ति। श्रीमन्तः राहुल शास्त्री महोदयाः। एते महोदयाः संस्कृत शिक्षकाः सन्ति। रज्जू भैया सैनिक विद्या मंदिरम खंडवाया बुलंदशहर अत्र भवताम् अभिनंदनं वर्तते। सरस्वती नमस्तुभ्यं वरदे कामरूपिणीं विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा। सिद्धिर्भवतु मे सदा। मातुः सरस्वत्याः कृपाप्रसादं प्राप्तुं सरस्वती वन्दनायै उषा महोदयाम् आह्वयामि। उषा महोदया सरस्वती वन्दना कृत्वा सत्रस्य शुभारम्भं कारयति इति। हरि ओम। ध्वनि कक्षति वा मम? आं गुरुजी। आं महोदय। अस्तु। हाँ, उषा महोदया। नास्ति वा? अस्तु। उदय प्रताप मदान महोदय करोतु। डोली महोदय जी करिष्यति। हरि ओम महोदय। डोली महोदय नाम अस्तु। हाँ, अस्माकं मध्ये डाली महोदया अस्ति। सा सरस्वती वन्दना करिष्यति। अतः डाली महोदया सरस्वती वन्दनां प्रस्तौतु इति। नमो नमः सर्वेभ्यः। या कुन्देन्दु तुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्कर प्रभृतिभिर्देवैः सदा वन्द्या सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। शुक्लां ब्रह्म विचारसार परमाम् आद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीम् अभयदां मोहान्धकारापहाम्। हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां। सरस्वती माता की जय। धन्यवाद। स्वागतम। जयतु सरस्वती मातु। सरस्वती वन्दना कृतवत्यै महोदयायै सादरं धन्यवादः। अस्मिन् एव क्रमे यथा अस्माकं नियमः अस्ति, शारदास्मरण पश्चात् वयं संस्थानगीतिकायाः
कुर्मः। अतः संस्थान गीतिकायै गायत्री सांख्यला महोदयां निवेदयामि। गायत्री सांख्यला महोदया संस्थान गीतिकां प्रस्तौतु इति। गायत्री महोदया। अस्तु, सम्भवतः नास्ति। उदय प्रताप महोदय हैंड रेस कृतवान्, भवान् करिष्यति वा संस्थान गीतिका? अस्तु। आम् साधु मम पार्श्वे मेसेज कृतवती, अहं पुनः कारयामि। अस्तु, चिन्ता जी जी। हाँ, उदय महोदय, भवान् हैंड रेस कृतवान्, भवान् करिष्यति वा? पुष्पा महोदयायाः नाम स्वीकरोतु। पुष्पा महोदया। जी, पुष्पा महोदया। अस्माकं मध्ये पुष्पा महोदया अस्ति। हाँ, पुष्पा महोदया संस्थान गीतिकां प्रस्तौतु इति। अस्ति वा पुष्पा महोदया? महोदय मैं करूं? जी करोतु। धन्यवाद। श्रुति सार भार विचार हारम ग्राहयत प्रतिपलमलम निज संस्कृत। यही बोलना है ना? आमां करोतु। निज संस्कृतिं जगमोहिनीं संवर्धयत कविकुलकलम् ऋषिमुनिमहापुरुषादिभूषित संस्कृतं जनयत श्रुतं संस्थानमेतज्जयतु भुवि उत्तरप्रदेशमद्भुतं वसुधादिकविकमनीय रचना सारकं गुणिमन्दिरं भवभूति पंचम वेद भारत भाव भावन चंदिरम कवि कालिदास कला कलाप दर्शयत कवि संस्कृतं संस्थानमे तज्जयतु भुवि उत्तर प्रदेशजमद्भुतं प्राकृत कवित्व विकास मृदुपालिकाव्य विभावकं पुरुषार्थ पथ सर्जकं प्रादेशिकं गुरुदर्शकं भाषा प्रसारण धर्मलीनमलौकिकम् उद्भावितं संस्थानं तज्जयतु भुवि उत्तर प्रदेशजमद्भुतं योग प्रयोग पुरोहितादिसुराष्ट्र वैभवरक्षकम् इन्द्रानिमीलित चक्षुषां श्रुतमेव नेत्रविमोचकं साहित्यदर्शन मूलभित्ति नवीन कविगुणशोधकं संस्थान तज्जयतु भुवि उत्तर प्रदेशजमद्भुतं संस्थानमेतज् जयतु भुवि उत्तर प्रदेशजमद्भुतं। धन्यवाद। हरि ओम। जी धन्यवादः। संस्थानमेतज्जयतु भुवि उत्तर प्रदेशजमद्भुतं
उत्तर प्रदेश अजमद्भुतम। धन्यवादाः महोदयाय, भवती बहु उत्तम रीत्या सुमधुर गीतवते महोदयाय पुनरेकवारं धन्यवादः। अस्मिन् एव क्रमे स्वागत गीताय अहं ज्योत्सना कुलकर्णी महोदयाम् आकारयामि। ज्योत्सना कुलकर्णी महोदयस्य स्वागत गीतेन स्वागतं करोतु इति। ज्योत्सना कुलकर्णी महोदया। हरि ओम। आं सा कदापि तत्र न अस्ति। हरि ओम। ध्वनिः गच्छति वा मम? आमां ध्वनिः आगच्छति। हाँ, ज्योत्सना कुलकर्णी महोदया, कृपया स्वागत गीतेन महोदयस्य स्वागतं करोतु इति। शिवनारायण मिश्र महोदय भवान् कृपया करोतु। हरि ओम। मम ध्वनिः श्रूयते शिवनारायण मिश्र महोदय जी? आं महोदय, आं महोदय। भवान् करोतु। धन्यवादाः महोदय अवसरस्य कृते। प्रबल प्रेम के पाले पड़कर गुरु को नियम बदलते देखा, अपना मान भले ढल हिन्द्यां मास्तु महोदय, केवलं गीतं प्रयोगं करोतु। महामहनीय मेधाविन् त्वदीयं स्वागतं कुर्मः। महामहनीय मेधाविन् त्वदीयं स्वागतं कुर्मः। गुरुगीर्वाण भाषायाः त्वदीयं स्वागतं कुर्मः। महामहनीय मेधाविन् त्वदीयं स्वागतं कुर्मः। दिनं नो धन्यतं मे तत् इयं मङ्गलमयी बेला। दिनं नो धन्यतं मे तत् इमं मङ्गलमयी बेला। वयं यद्बालकायते वयं यद्बालकायते त्वदीयं स्वागतं कुर्मः। महामहनीय मेधाविन् त्वदीयं स्वागतं कुर्मः। महामहनीय मेधाविन् त्वदीयं स्वागतं कुर्मः। न कचित् भावना भक्तिः न कचित् साधना शक्तिः न कचित् भावना भक्तिः न कचित् साधना शक्तिः। परं श्रद्धा कुसुमाञ्जलिभिः त्वदीयं स्वागतं कुर्मः। परं श्रद्धा कुसुमाञ्जलिभिः त्वदीयं स्वागतं कुर्मः। महामहनीय मेधाविन् त्वदीयं स्वागतं कुर्मः। किमधिकं ब्रूमहे श्रीमन् निवेदन् मे तदेव
देवैकम् किमधिकं ब्रूमहे श्रीमन् निवेदन् मे तदेवैकं न बाला विस्मृतं नेया त्वदीयं स्वागतं कुर्मः महामहनीयमेधाविन् त्वदीयं स्वागतं कुर्मः महामहनीयमेधाविन् त्वदीयं स्वागतं कुर्मः न धूपं दीपनैवेद्यं न कचित् भक्तिसहित्य न धूपं दीपनैवेद्यं न केचित् भक्तिसहितं न पुष्पं चन्दनं श्रीमन् न पुष्पं चन्दनं श्रीमन् त्वदीयं स्वागतं कुर्मः महामहनीयमेधाविन् त्वदीयं स्वागतं कुर्मः महामहनीयमेधाविन् त्वदीयं स्वागतं कुर्मः गुरो गीर्वाणभाषायाः त्वदीयं स्वागतं कुर्मः त्वदीयं स्वागतं कुर्मः त्वदीयं स्वागतं कुर्मः। महामहनीय मेधाविन् त्वदीयं स्वागतं कुर्मः त्वदीयं स्वागतं कुर्मः। धन्यवादः महोदयाय। स्वागत गीतेन स्वागतं कृतवान्, अतः पुनरेकवारं धन्यवादः। अस्मिन् एव क्रमे प्रणतिभावैः व्याहरामः स्वागतं शुभवन्दनं स्वागतं शुभवन्दनं। समागतानां स्वागतं कर्तुम् अस्माकं समन्वयकेषु श्री आदरणीय दिव्यरंजन महोदयं सादरं प्रार्थयामि। महोदयः कृपया करोतु इति। ओम पावकानः सरस्वती वाजिनीवती यज्ञं वष्टोधिया वसु। ओम शांति शांति शांति। महोदयं हर्षस्य विषयः उत्तर प्रदेश संस्कृत संस्थानेन संचाल्यमानानां संस्कृत भाषा शिक्षण कक्षाणाम् अंतर्गतं प्रेरणा सत्रं समायोज्यते। अत्र अस्मिन्नेव सत्रे अस्माकं सौभाग्यं परम विद्वांसः अत्र उपस्थिताः सन्ति। आदरणीयः राहुल शास्त्री वर्याः येषां प्रेरणावचांसि वयमद्य पाथेयरूपेण श्रोष्यामः। सर्वादौ अहम् एतेषाम् उत्तर प्रदेश संस्कृत संस्थान पक्षतः हार्दं स्वागतं व्याहरामि। यद्यपि समेपि अस्मत् बान्धवाः अस्माकं पारिवारिकाः एव, पुनरपि सर्वादौ येषां निर्देशने सर्वाः योजनाः प्रचलन्ति तेषां निदेशकवर्याणाम् अथ च अस्माकं संस्थानस्य समेषामपि सम्माननीयानाम् अधिकारिणां प्रशिक्षण प्रमुखानां प्रशिक्षण समन्वयकानां ये अहर्निशं प्रयत्नशीलाः सन्ति, अहर्निशं संस्कृतभाषायाः प्रचार प्रसारे संलग्नाः सन्ति, अस्माकं समेषामपि प्रशिक्षकाणाम् अथ च यान् विना एतादृशी योजना न सम्भवेतेव
योजनायाः परिकल्पना एव न भवेत् तादृशाणां समेषामपि सरस्वती साधनतत्पराणां प्रशिक्षुणाम् उत्तर प्रदेश संस्कृत संस्थान पक्षतः हार्दं स्वागतं व्याहरामि। भवन्तः समेपि सत्रस्य आरम्भतः एव श्रद्धया निष्ठया च संस्कृतभाषां पठन्तः सन्ति। संस्कृतभाषा किमर्थं पठनीया, किं कः लाभः, किम् उद्देश्यम्, एतादृशविषयान् आधृत्य वयं पाठेयं प्रायः प्राप्स्यामः। भवद्भ्यः सर्वेभ्यः पुनरेकवारं शुभकामनाः, स्वागतं। यथा भवन्तः अत्र पठन्ति तथैव अन्यानपि प्रेरयन्तु। ते अस्माकं या दैवीयगिरा अस्ति संस्कृतम्, अस्माकं भारतस्य तस्य या भाषा अस्ति संस्कृतम्, एतस्याः भाषायाः पठनं समेपि कुर्युः, येन भवन्तः समेपि तैः सह अपि वार्तालापं कर्तुं शक्नुवन्ति, अवसरं प्राप्स्यन्ति अभ्यासाय। एतावदेव विनिवेद्य पुनरेकवारं स्वागतं, शुभकामनां च व्याहरन् स्वां गिरां विरमामि। धन्यवादः। महोदयस्य कृते सादरं धन्यवादाः। अग्रे अनुभवकथनक्रमे अनुभवकथनाय अहं नीतू सक्सेना महोदयाम् आह्वयामि। नीतू सक्सेना महोदया अनुभवं प्रस्तौतु इति। सर्वेभ्यो नमो नमः। मम नाम नीतू सक्सेना, मम जनपदस्य नाम बरेली। अहम् अनुभवं वदामि। एकं निवेदनमस्ति सर्वेषां कृते, कृपया वीडियो ऑन कृत्वा एव वदन्तु। महोदय, अहं बहिः अस्मि। अस्तु अस्तु। उत्तर प्रदेश संस्कृत संस्थानेन ऑनलाइन शिक्षण योजना अतीव लाभप्रदा अस्ति। तदर्थं संस्कृत संस्थानेन निर्देशक विनय श्रीवास्तव महोदयं, दिव्यरंजन महोदयं, सन्वयकं धीरज मैठाणी महोदयं, अनिल गौतम महोदयं, राधा शर्मा च बहुशः धन्यवादः। तेषां सफल प्रयास कारणात् एषा योजना सुचारुतया चलन् अस्ति। यस्मिन् शिक्षकः अमित महोदय बहु परिश्रमेण सम्पूर्णेन च सरल संस्कृत पाठयितुं यथाशक्ति प्रयतते। अमित महोदयस्य अस्य प्रयासस्य कारणात् सर्वे छात्राः सम्यक् संस्कृतं वक्तुं शिक्षन्ते। अमित महोदयस्य वर्गस्य वातावरणम् अतीव अनुशासितम् अस्ति। महोदयस्य अस्याः निस्वार्थसेवायाः कृते सर्वेषां छात्राणां परतः श्रीमान् कृते बहुशः धन्यवादः। धन्यवादः। धन्यवादः महोदयायै। अस्मिन् एव क्रमे संस्कृतगीताय वाणी शर्मा महोदयाम् आकारयामि। वाणी शर्मा महोदया कृपया संस्कृतगीतं प्रस्तौतु इति। धन्यवादः महोदय। भारतं भारतं भवतु भारतं, भारतं भारतं भवतु भारतं। शक्तिसंहृतं युक्तिसंहृतं, शक्तियुक्तिसंहृतं भवतु भारतं। भारतं भारतं भवतु भारतं, भारतं भारतं भवतु भारतं। शस्त्रधारकं शास्त्रधारकं, शस्त्रधारकं शास्त्रधारकं, शस्त्रशास्त्रधारकं भवतु भारतं। भारतं भारतं भवतु भारतं, भारतं भारतं भवतु भारतं। रीतिसंस्कृतं नीतिसंस्कृतं, रीतिसंस्कृतं नीतिसंस्कृतं, रीतिनीतिसंस्कृतं
भवतु भारतम् भारतं भारतं भवतु भारतम् भारतं भारतं भवतु भारतम् कर्मनैष्ठिकं धर्मनैष्ठिकं कर्मनैष्ठिकं धर्मनैष्ठिकं कर्म धर्मनैष्ठिकं भवतु भारतम् भारतं भारतं भवतु भारतम् भक्ति साधकं मुक्ति साधकं भक्ति साधकं मुक्ति साधकं भक्ति मुक्ति साधकं भवतु भारतम् भारतं भारतं भवतु भारतम् भारतं भारतं भवतु भारतम् जयतु संस्कृतं जयतु भारतं। धन्यवादः महोदय। धन्यवादः महोदयाय। भारतं भारतं भवतु भारतं भवतु भारतम्। अस्मिन् एव क्रमे सुभाषिताय शिवनारायण महोदयं निवेदयामि। शिवनारायण महोदय कृपया सुभाषितं प्रस्तौतु इति। धन्यवाद महोदय। हीयते हि मतिस्तात हीनैः सह समागमात् हीयते हि मतिस्तात हीनैः सह समागमात् समयश्च समतामेति विशिष्टैः च विशिष्टताम् समयश्च समतामेति विशिष्टैः च विशिष्टताम्। संस्कृते भावार्थः जघन्य जनसंगेन अस्माकं बुद्धिः अपि जघन्यः भवति समानजनैः सह भूत्वा बुद्धिः समं तिष्ठति एवं असाधारण जनसंगेन च असाधारणं भवति। भावार्थः हीन व्यक्तियों की संगति से अपनी बुद्धि भी हो जाती है, समान व्यक्तियों के साथ रहने से समान बनी रहती है और विशिष्ट व्यक्तियों की संगति से विशिष्ट हो जाती है, यानी जैसी संगति वैसी रंगति। दूसरा सुभाषित है उदये सविता रक्तो रक्तश्चास्तमये तथा संपत्तौ च विपत्तौ च महता मेक रूपता संपत्तौ च विपत्तौ च महता मेक रूपता। संस्कृते भावार्थः यथा सूर्योदय समये सूर्यास्त समये च रक्तवर्णस्य भवति तथैव ये सुख दुःख समृद्धि दुःखेषु समानाः एव तिष्ठन्ति ते एव वास्तविकाः महापुरुषाः। अर्थात जिस प्रकार उदय होते समय सूर्य लाल होता है और अस्त होते समय भी लाल होता है, उसी प्रकार सुख और दुख, संपत्ति और विपत्ति में जो एक समान रहते हैं वही वास्तविक महापुरुष होते हैं। धन्यवादः महोदयाय। बहु उत्तमं सुमधुरं भवान् सुभाषितं प्रस्तौतुं कृतवान्, अतः पुनः एकवारं धन्यवादः। लघुकथा कथनाय शोभारानीं महोदयाम् आकारयामि। शोभारानी महोदया। नमस्ते नमस्ते नमो नमः। नमः सर्वेषां कृते नमस्कारः। अहम् एकां कथां वदामि। कथायाः नाम हाँ करोतु। चतुरः काकः। एकस्मिन् वने अनेके काकाः वृक्षस्य शाखासु वसन्ति। वृक्षस्य अधः कोटरे एकः सर्पः वसति। यदा काकाः प्रातः बहिः आहारार्थं गच्छन्ति तदा सर्पः वृक्षम् आरुह्य काकशिशून् खादति। काका दुःखिता। तदनन्तरं ते एकं वृद्धकाकं साहाय्यं याचन्ति। वृद्धकाकस्य उपदेशम् अनुसृत्य एकः
धीरः काकः नदीं गच्छति। तत्र राजकुमारी स्नानं करोति। तस्याः आभरणं नदीतीरे शिलायाम् अस्ति। काकः आभरणम् आदाय वृक्षं प्रति गच्छति। तदा राजकुमार्याः सेवकाः काकम् अनुगत्य वृक्षस्य समीपं गच्छन्ति। काकः आभरणं वृक्षसमीपस्थे बिले क्षिपति। सेवकाः तत् दृष्ट्वा बिलस्य बहिर्भागं दण्डैः ताडयन्ति। सर्पः बहिः आगच्छति। सेवकाः सर्पं मारयन्ति। कथां समापयामि। धन्यवादः महोदय। जी धन्यवादः भवत्यै। धन्यवादः महोदय। अधुना यस्य वयं प्रतीक्षारताः स्मः सः समयः आगतम्। विलम्ब्य संस्कृतस्य परं विदुषः अस्मन्मध्ये समागतान्। संस्कृत शिक्षकाः रज्जू भैया सैनिक विद्या मंदिरम खंडवाया बुलंदशहर देवभूमि वास्तव्यान देववाणी समुपासकान नृसिंह राहुल शास्त्री महोदयान सादरं विनिवेदयामि यत् स्वीयेन आशीर्वचनेन अस्मान् अभिषिञ्चन्तु। श्रीमन्तः राहुल शास्त्री महोदयाः। यभूतं च भव्यं च सर्वं यश्चादितिष्ठति स्वर्यस्य च केवलं तस्मै ज्येष्ठाय ब्रह्मणे नमः। तस्मै ज्येष्ठाय ब्रह्मणे नमः। उत्तर प्रदेश संस्कृत संस्थानस्य आदरणीयाः प्रशिक्षकाः आचार्य अमित सांवेदी, भगिनी मीना महोदय, दीपमाला महोदय, विष्णु पाठक महोदयाः, अत्र उपस्थितः आचार्य दिव्य रंजन महोदयाः, सर्वेषां कृते सर्वप्रथम धन्यवादः कि यत् मह्यम् अवसरं दत्तवन्तः भवतां सर्वेषां दर्शनानां कृते। उत्तर प्रदेश संस्कृत संस्थान द्वारा संस्कृत संभाषण शिबिराणि प्रचलन्ति एव ऑनलाइन माध्यमेन। सर्वेभ्यः मम ध्वनिः श्रूयते वा? आम् आम् सम्यक् श्रूयते। शोभनम् शोभनम्। एषा परंपरा संस्कृत भारत्याः अपि अस्ति तथा संस्कृत उत्तर प्रदेश संस्कृत संस्थानस्य अपि अस्ति। एते सर्वे अपि संस्कृताय स्वजीवनम् अर्पयन्तः सन्ति। संस्कृताय किमर्थम्? अस्माकं मनसि एका जिज्ञासा उत्पद्यते यत् संस्कृतं किमर्थम्? आधुनिक समये संस्कृतस्य महत्त्वं किम्? संस्कृतस्य आवश्यकता का इति विषये वयं चिन्तनं कुर्मः। आधुनिकतां जनाः इच्छन्ति एव, किन्तु आधुनिकतया सह संस्कारः अपि सभ्यता अपि अस्माकम् उन्नतं चिन्तनमपि स्यात्। तद्निमित्तं संस्कृतम् अनिवार्यम् अस्ति। संस्कृतेन विना जीवनं सुदृढं न भवितुं शक्नोति इति मम मतमस्ति। अद्यत्वे वयं सर्वत्र एव पश्यामः, सम्पूर्ण विश्वे
सर्वत्र कोलाहलः अस्ति। एकः देशः अपरेण देशेन सह शत्रुभावं प्रदर्शयति। अस्माकं प्रतिवेशिनी अस्मान् प्रति मित्रता भावं न प्रदर्शयति। तद् चिन्तनं संस्कृत भारत्याः अथवा संस्थानस्य अस्ति। वयं सर्वे परस्परं मिलित्वा संस्कृतस्य सम्भाषणं कुर्मः, संस्कृतं पठामः। किमर्थं? संस्कृते यथा वयं सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः इति परिकल्पना केवलं संस्कृतवाङ्मये अस्ति। यथा अस्माकं चिन्तनं भविष्यति यत् संस्कृतम् अस्माकं हृदये मित्रतायाः भावनाम् आनयति, तो संसारे कुत्रापि द्वेषः न भविष्यति, संसारे कुत्रापि कोलाहलः न भविष्यति, संसारे कुत्रापि दुःखं न भविष्यति। अतः संस्कृतम् अनिवार्यम् अस्ति। सर्वप्रथम तो इदं ये संस्कृतज्ञाः, संस्कृत संभाषणशीलाः, संस्कृत विद्वांसः भवन्ति, तेषां मनसि कदापि वैरभावं न भवति। एतत् चिन्तनमेव अस्ति। यथा महोदयाः सुभाषितम् उच्चारितवन्तः, सुभाषितमेव अस्ति। सुभाषितम् अस्माकं वचनानि, अस्माकं वाक्यानि सुन्दराणि मधुराणि भवन्तु। यदि मधुराणि भवन्ति चेत्, उत्तमानि भवन्ति चेत् अस्माकं जीवने शत्रुभावः एव न भविष्यति। संस्कृतस्य लाभः अनेकः। ये शिक्षकाः सन्ति तेषां कृते संस्कृतं बहु अनिवार्यम्। बालानाम् उन्नति कुर्वन्ति, बालानां मनोदशाम् ऊर्ध्वगतिं नयन्ति, तो तेषां कृते अनिवार्यम् अस्ति संस्कृतम्। ये चिकित्सकाः सन्ति तेषां कृते आयुर्वेदः अस्ति। आयुर्वेदे सर्वं संस्कृतमेव लिखितम् अस्ति। आयुर्वेद माध्यमेन वयं कथं स्वास्थ्य लाभं कुर्मः इति चिन्तनम् अस्माकं संस्कृत माध्यमेन भवितुं शक्नोति। ये योगिनः भवन्ति, शरीरं स्वस्थम् इच्छन्ति, ते योगं कुर्वन्ति। योग माध्यमेन अनुलोम विलोम इति प्राणायामः कुर्वन्ति। यदा एते महोदय पाठितवन्तः, अमित महोदय, मीना कुमारी महोदय, दीपमाला, विष्णु पाठक महोदय पाठितवन्तः, रामः, मोहनः, श्यामः इति कृत्वा वयं पठितवन्तः एव। पठितवन्तः अथवा न? तो रामः मोहनः इति श्वासेन यदा अस्माकं श्वासः वेगेन बहिरागच्छति, तत्र प्राणायामः भवति। फलं गृहं मन्दिरं इति कृत्वा यदि वदामः, तो तत्रापि भ्रामरे प्राणायामः भवति। तो संस्कृत माध्यमेन अस्माकं स्वास्थ्य लाभः भवति। यदि संसारे सर्वोत्कृष्टं धनम् अस्ति, तो स्वास्थ्य लाभः अस्ति। अस्माकं स्वास्थ्यं सम्यक् अस्ति, तो वयं सर्वं कर्तुं शक्नुमः। केवलं संस्कृत संभाषण माध्यमेन अस्माकं स्वास्थ्य लाभः भवत्येव। सामाजिक कार्यकर्तारः ये समाजे भवन्ति। सामाजिकाः तो वयं सर्वे एव, शिक्षकाः भवन्तु, चिकित्सकाः भवन्तु, अभियन्तारः भवन्तु, सर्वेपि सामाजिकाः एव। समाजे यदि वयं अन्येन सह व्यवहारं कर्तुम् इच्छामः चेत् संस्कृत माध्यमेन कुर्मः। संस्कृतेन को लाभः इति अस्माकं संस्कृतस्य चिन्तनम् अस्ति। केवलम् अस्माकं चिन्तनमेव न,
संस्कृतम् अस्माकं देववाणी, संस्कृतम् अस्माकं ऋषिवाणी, देवानां भाषा ऋषीणां भाषा अस्ति। यथा ऋषीणां जीवनम् आसीत् उत्कृष्टम् उन्नतम् आसीत्, तादृशमेव अस्माकं जीवनं भवेत्। सैनिकाः भवन्तु, येषां शौर्यविषये संस्कृत वाङ्मये बहु विस्तृतम् अस्ति। संस्कृत भाषा प्रत्येक क्षेत्रे मनुष्यस्य उन्नतिं कर्तुं महत्वपूर्णं साधनम् अस्ति संस्कृतमेव। वयं सर्वे श्रुतवन्तः एव, वयं सङ्गणकमाध्यमेन टङ्कनं कुर्मः, टैपिङ्ग्। तत्र टैपिङ्ग् इत्यस्य आवश्यकता भवति, किन्तु नाम वयं श्रुतवन्तः सूपर् कम्प्यूटर् इत्यस्य, तत्र टैपिङ्ग् इत्यस्य आवश्यकता एव नास्ति। टैपिङ्ग् इत्यस्य आवश्यकता नास्ति तर्हि कार्यं कथं करोति? तत्र कार्यं करोति अस्माकं भाषया, अस्माकं ध्वन्या। ध्वनेः कृते भाषा अपेक्षिता अस्ति। तो नासा द्वारा उक्तं यत् संगणकस्य कृते सर्वोत्तमा भाषा संस्कृत भाषा अस्ति। यथा मैं पूर्व में उक्तं कि अस्माकं कृते रामः, श्यामः, मोहनः, सीता, राधा इति शब्दाः सन्ति। तेषाम् एकम् उच्चारणं बहु विशिष्टम् अस्ति। केवलम् उच्चारण स्थानानि वर्णशः अस्माकं उच्चारणं कथं भवति इति केवलं संस्कृत भाषायाम् अस्ति। अकुः विसर्जनं कण्ठा, अस्माकं कण्ठद्वारा कस्य कस्य वर्णस्य उच्चारणं भवति, मूर्धया कस्य कस्य वर्णस्य उच्चारणं भवति इति नासायाः वैज्ञानिकाः अपि उक्तवन्तः यत् संस्कृतम् आगामिनि काले सर्वोत्तमा भाषा भविष्यति। पूर्वं तो आसीत् एव, किन्तु अग्रे भी भविष्यकाले भी भविष्यति एव। आगामी कालः संस्कृत कालः एव भविष्यति। एतत् सर्वं कथम्? अस्माकं सर्वेषां सहयोगेन एव, अस्माकं सर्वेषां सेवा भावनया एव भविष्यति एव। यथा एते महोदयाः सर्वे अपि महोदयाः संस्कृतं पाठयन्ति, एकैकं शब्दं पाठयन्ति। अधुना अस्माकमपि दायित्वम् अस्ति। वयमपि संस्कृतं यत्किमपि पठितवन्तः, सः रामः, सः बालकः, अहं गच्छामि, सः पठति, ते पठन्ति, अहं पठामि, वयं पठामः इति कृत्वा वयं सर्वे पठितवन्तः। तेषां सर्वेषां बिन्दूनां, तेषां सर्वेषां वाक्यानां वयं प्रतिदिनं जीवने प्रयोगं कुर्मः। तेषाम् एकम् उच्चारणं प्रतिदिनमेव लघु लघु बालान् पठामः। इदानीं वयं सर्वे ऑनलाइन माध्यमेन अत्र उपविष्टवन्तः सन्ति। ऑनलाइन इत्यस्य कालः अस्ति। ऑनलाइन माध्यमेन अपि वयं संस्कृतेन प्रचार प्रसारं कर्तुं शक्नुमः। प्रतिदिनं फेसबुक मध्ये, व्हाट्सएप मध्ये भवन्तः एकं शब्दम् उच्चारयन्तु अथवा सुभाषितं लिखन्तु, एकं वाक्यं लिखन्तु, किमपि शुभकामनाः प्रेषयन्तु। शुभकामनाः यदि भवन्तः प्रेषयन्ति चेत् संस्कृतमाध्यमेन एव प्रेषयन्तु। स्वबन्धूनां पार्श्वे, सम्बन्धिनां पार्श्वे, मित्राणां पार्श्वे यदि भवन्तः सन्देशं प्रेषयन्ति, प्रातःकाले प्रेषयन्ति सुप्रभातं, नमो नमः, कथम् अस्ति भवान्, कथम् अस्ति भवती इति कृत्वा वयम् अभ्यासं कर्तुं शक्नुमः। लघु लघु वाक्यानि अस्माकं पार्श्वे सन्ति चेत् वयम् अन्यान् बालकान् अपि पाठयितुं शक्नुमः। लघु लघु बालाः अस्माकं
गृहे भवन्तु अस्माकं प्रतिवेशे भवन्तु तान् बालकान् आनयामः तान् पाठयितुं शक्नुमः एषः चषकः एषा लेखनी एवं कृत्वा वयं पाठयितुं शक्नुमः। प्रतिदिनं सङ्कल्पं कुर्वन्तु अद्य आरभ्य मम भाषा संस्कृत भाषा भविष्यति, मम भाषा संस्कृत भाषा भविष्यति। बहु सरल उपायः वयं केवलं वदामः मुखेन कथञ्चिदपि अहं किञ्चित् संस्कृतं जानामि किन्तु मम भाषा संस्कृतम् अस्ति इति मत्वा अहं गौरवान्वितः अनुभवामि। मम भाषा संस्कृतम् अस्ति इति ज्ञात्वा अहं बहु हर्षितो अस्मि। अहं बहु सौभाग्यशाली अस्मि यत् अहं संस्कृतेन सम्भाषणं करोमि। उत्तर प्रदेश संस्कृत संस्थान द्वारा एतद् सौभाग्यं मह्यं लब्धम्, अतः अहम् एतस्य सदुपयोगं करिष्यामि। अहं पठितवान् अन्यान् जनान् पाठयिष्यामि। संस्कृत भारत्याः एकं गीतम् अस्ति, पाठयेम संस्कृतं जगति सर्वमानवान् प्रापयेम भारतं सपदि परं वैभवम्। अस्माकं भारतमाता अस्माकं भारतदेशः पुनर्विश्वगुरु कथं भवेत् इति चिन्तनम् अस्माकम् इति एव कार्यशैली अस्माकं भवेत्। तद् भविष्यति संस्कृत माध्यमेन। अस्माकं लक्ष्यम् एकः एव भवेत् यत् वयं संस्कृत माध्यमेन स्वकीयस्य उन्नतिं कथं कर्तुं शक्नुमः। अस्मासु बहवः जनाः बहुषु क्षेत्रेषु कार्यं कुर्वन्तः स्मः। यथा कश्चित् शिक्षकः अस्ति, कश्चित् अभियन्ता अस्ति, कश्चित् सामाजिक कार्यकर्ता अस्ति, कश्चित् अन्य क्षेत्रे कार्यं करोति, किन्तु सर्वेषां भावः एकः एव भवति, अहं स्वक्षेत्रे कथम् उन्नतिं कुर्याम्। संस्कृते सर्वेषु क्षेत्रेषु संसारस्य यानि अपि क्षेत्राणि सन्ति तेषु सर्वेषु क्षेत्रेषु उन्नतिं कर्तुं बहूनि साधनानि सन्ति, किन्तु तद् साधनम् अहं कथं प्राप्नुयाम्? स्वजीवने तद् अस्माकं कर्तव्यमस्ति। वयं सर्वे एतेषां विदुषाणां माध्यमेन वयं तत् साधनं प्राप्तुं शक्नुमः। उत्तर प्रदेश संस्कृत संस्थान द्वारा वयं एतत् साधनं प्राप्तुं शक्नुमः। अस्माकं लक्ष्यम् इदमेव भवेत् कि मम मुखे यत् संस्कृतम् अस्ति अहं कथम् अन्येषां बालानां कृते कथम् अहं सम्भाषणं कुर्याम्। सम्भाषणं कथं? लघु लघु बालाः भवन्ति, तेषां कृते लघु लघु गीतिकाः भवन्ति, लघु लघु नाटकानि भवन्ति। यदा भवन्तः एका महोदया कथां श्रावितवती, वयमपि तथैव लघु लघु बालान् कथां श्रावयामः। तेन बालानामपि बौद्धिक विकासः भविष्यति, अस्माकमपि मुखे संस्कृतस्य सम्भाषणस्य विकासः भविष्यति। अस्माकं जीवने अपि संस्कृतस्य वृद्धिर्भविष्यति। एवं कृत्वा एव वयं प्रतिदिनमेव संकल्पं कुर्मः अहं स्वजीवने सर्वदा संस्कृतेन एव व्यवहारं करिष्यामि। लक्ष्यं ऑनलाइन भवतु अथवा ऑफलाइन भवतु, कथमपि मम भाषा संस्कृतम् अस्ति, मम मुखे संस्कृतम् अस्ति, अहं संस्कृतेन सम्भाषणं करोमि, किन्तु अन्य मम परिवारजनाः, मम मित्राणि, मम प्रतिवेशिनः, मम सम्बन्धिनः कथं संस्कृतज्ञाः भवेयुः इति चिन्तनम् अस्माकं स्यात्। कि संस्कृतं कि जनवाणी कथं भवेत्, एषा भाषा कथं
अन्येषां पार्श्वे गच्छेत् इति चिन्तनम् अस्माकं भवतु। वयं प्रतिदिनमेव अन्यान् पाठयामः, अन्यान् एकमेकं शब्दं अन्यान् वदामः। लघुबालः भवतु, वृद्धा भवतु, गृहे माता पिता केऽपि तैः किञ्चित् किञ्चित् संस्कृतस्य शब्दाः तेषां पुरतः आनयन्तु। यदि ते शब्दाः तेषां पुरतः आगच्छन्ति, स्वागतम् आगच्छन्तु इति कृत्वा एव नमो नमः, तो संस्कृतस्य प्रचारः भविष्यति, अस्माकं मुखे संस्कृतं भविष्यति, अस्माकं संस्कृत सम्भाषणं बहु सुदृढं भविष्यति। एवं कृत्वा एव अधुना वयं जानीमः कि सर्वत्र आङ्ग्लभाषायाः जनाः बहु प्रयोगं कुर्वन्ति। आङ्ग्लभाषां ज्ञात्वा अथवा उच्चारयित्वा जनाः गौरवान्विताः भवन्ति इति जनानां कल्पना। किन्तु आङ्ग्लभाषायाम् अपि संस्कृतस्य शब्दाः एव सन्ति। संसारस्य याः भाषाः सन्ति तासु अधिकासु भाषासु संस्कृत शब्दाः एव सन्ति। भारतीय भाषासु तो सन्ति एव, किन्तु अन्यासु भाषासु वैदेशिकासु भाषासु अपि संस्कृत शब्दाः, यतोहि अस्माकं भाषा संसारस्य प्राचीनतमा भाषा अस्ति। संस्कृते वेदाः, पुराणानि, शास्त्राणि, उपनिषदाः सर्वेपि ग्रन्थाः संस्कृत भाषायामेव सन्ति। अतः अस्माभिः सर्वैः संस्कृतस्य सम्भाषणाय, संस्कृतस्य प्रचार प्रसाराय अभ्यासः एव निष्करणीयः। वयं परस्परमेव अन्यैः जनैः सह यदि सम्भाषणं कुर्मः तो संस्कृत माध्यमेन, अस्माकम् एकमेव माध्यम भवेत्, तद् माध्यम भवेत् संस्कृत माध्यम। संस्कृत उत्तर प्रदेश संस्कृत संस्थान द्वारा अनेकानि शिबिराणि, अनेकानि वर्गाः ऑनलाइन माध्यमेन ऑफलाइन माध्यमेन अपि भवन्ति। तेषु वयं भागं गृहीत्वा संस्कृतं पठितुं शक्नुमः। अस्माकं गृहे ये अपि उत्सवाः भवन्ति तेषु उत्सवेषु वयं संस्कृतस्य लघु लघु वाक्यानि लिखित्वा संश्लेषयितुं शक्नुमः। अद्य कश्चित् जन्मदिवसः अस्ति तो शुभकामना दत्वा भवते जन्मदिवसस्य हार्दाः शुभकामनाः। कश्चित् पर्व आगच्छति तस्मिन् पर्वणि वयं शुभकामनां दातुं शक्नुमः। वैवाहिक महोदय म्यूट अस्ति संभवतः, किं ध्वनिः न आयाति। हरि ओम्। अधुना आमां। तो वयं प्रतिदिनमेव अस्माकं लक्ष्यम्, अहं संस्कृतस्य वाक्यं लिखामि, अहं संस्कृतं वदामि, अहम् अन्यान् अपि पठामि। प्रातःकाले उत्थाय यदि वयं दूरवाणीं पश्यामः तत्र लिखामः 5-6 जनानां कृते सुप्रभातं महोदय, कथम् अस्ति, अद्यतन सुविचारः, अद्यतन सुभाषितम् इति कृत्वा वयं भवान् सन्देशं प्रेषयति। कश्चित् शिक्षकः भवति, अन्य रोगी भवति, तेषां कृते अपि जपं कुर्मः। एवं कृत्वा वयं कर्तुं शक्नुमः। महोदयस्य अन्तर्जाल समस्या वर्तते, अहं चिन्तयामि। महोदय समय अस्ति वा इदानीमपि? आं महोदय, पूर्णं करोतु। तो
वयं संकल्पिताः भवेम संस्कृतं प्रति, संस्कृतमाध्यमेन अस्माकम् उन्नतिः कथं भवेत् इति चिन्तनम् अस्माकं स्यात्। संस्कृतं संसारस्य प्राचीनतमा भाषा तो अस्ति एव, किन्तु तेन सह संसारस्य येपि क्षेत्राणि सन्ति तेषु सर्वेषु क्षेत्रेषु संस्कृतं बहु उत्कृष्टं साधनम् अस्ति। तो एते संस्कृत माध्यमेन वयम् उन्नतिं प्राप्नुयाम्। प्रतिदिनं अहं पुनः वारं वारं वदामि, प्रतिदिनं संस्कृतस्य प्रचारं प्रसारं तो स्वमेव भविष्यति यदि वयं सम्भाषणं कुर्मः। कश्चित् अशुद्धं वदति चिन्ता नास्ति, शुद्धं वदन्तु अशुद्धं वदन्तु कथञ्चित् अपि वदन्तु, किन्तु वदन्तु। अस्माकं सम्भाषणेनैव अस्माकं भाषा सुदृढा भविष्यति, अस्माकं संस्कृत सम्भाषणम् उत्तमं भविष्यति। वयं कुत्रचित् यात्रां कुर्मः, वयं कुत्रचित् गच्छामः, तत्रापि संस्कृतेन सम्भाषणमेव कुर्मः। अद्य सर्वे मया सह वदन्तु, संकल्पं कुर्वन्तु, वदन्तु अहम् अद्य आरभ्य संस्थान द्वारा उत्तर प्रदेश संस्कृत संस्थान द्वारा संभाषणं कृत्वा निरन्तरं ध्वनि न आगच्छति। स्वजीवने संस्कृतस्य प्रचार प्रसाराय संस्कृत सम्भाषणं करिष्यामि। संस्कृतं जनभाषा भवेत्। मम लक्ष्यं अतः अहं संस्कृतेन व्यवहारं करिष्यामि। अतः अहं पुनः प्रार्थयामि यत् सर्वेपि भवन्तः संस्कृतेन सम्भाषणं कुर्वन्तु, संस्कृतेन प्रचार प्रसारं कुर्वन्तु। अतः भवतां सर्वेषां धन्यवादः। उत्तर प्रदेश संस्कृत संस्थानस्य महोदयस्य धन्यवादः। प्रशिक्षण प्रमुख श्री धीरज मैटर महोदय धन्यवाद महोदय। धन्यवाद। धन्यवादः महोदयेभ्यः। धन्यवादः महोदयेन उक्तं यथा अस्माकं जीवनेषु संस्कृतं कथं भवेत्, इतोपि संगणकम् अपि यत् सर्वासु भाषासु उत्तमा भाषा अस्माकं संस्कृत भाषा आदि विषये भवन्तः उक्तवन्तः। अतः सादरं धन्यवादः। सम्बन्धेन वयं तथैव भवतां भामो हि सज्जनाः
सादरं धन्यवादान् व्याहरामि। भवदीय मार्गदर्शनं वयं पाथेयरूपेण स्वीकृत्य कार्यं करिष्यामः। पुनः पुनः धन्यवादः। धन्या भारत भूरेशा, धन्या अस्माकं परंपरा, धन्या अस्माकं परंपरा। समागतेभ्यः धन्यताम् आविष्कर्तुम् अतीव कुशलतया ऑनलाइन संभाषण योजनायाः अस्याः प्रशिक्षिकां मीना महोदयां सस्नेहं प्रार्थयामि। श्री मीना महोदय धन्यवादं ज्ञापनं करोतु इति। मीना महोदय। धन्यवादाः महोदय। वागार्थाविव सम्पृक्तौ वागार्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। सर्वेभ्यो नमस्काराः। उत्तर प्रदेश संस्कृत संस्थानेन ऑनलाइन प्रशिक्षण पाठ्यक्रम निर्माण योजनायाः अंगत्वेन संचालितानां प्रथम द्वितीय स्तर संस्कृत भाषा शिक्षण कक्षाणां माध्यमेन प्रेरणा सत्रं समाचर्यते। तस्य अंतर्गते आयोजिते कार्यक्रमे अस्मिन् भवतां सर्वेषाम् अपि अहं हार्दं स्वागतम् अभिनन्दनं च करोमि। अद्य अस्माकं परम सौभाग्यं वर्तते यत् संस्कृतस्य परम विद्वांसाः अस्मन् मध्ये समागताः सन्ति। श्रीमन्तः राहुल शास्त्री महोदयाः। एते महोदयाः बुलंदशहरे स्थिते खंडवाया जिलायां रज्जू भैया सैनिक विद्या मंदिरे संस्कृत प्राध्यापक रूपेण पदम् अलङ्कुर्वाणाः सन्ति। एते महोदयाः अस्मान् केवलं न बोधितवन्तः अपितु प्रेरितवन्तः यत् यदि वयं संस्कृतं पठामः चेत् तदा संस्कारयुक्ताः भवामः इति उक्ते अस्माभिः केवलं संस्कृतं पठनीयं नास्ति अपितु व्यवहारे अपि आनीतव्यमस्ति। पुनः यथा नासा अंतरिक्ष केन्द्रं यदस्ति ततः अपि आगतमासीत् यदा वयं संस्कृतं पठामः संस्कृतस्य उच्चारणं कुर्मः संस्कृत भाषां वदामः चेत् तदा अस्माकं मुखे कदापि कैंसर रोगः न भवति। पुनः अस्माकं उच्चारण कौशलम् अपि वर्धते। उच्चारण कौशलं शुद्धं भवति। तद् महोदयेन अपि उक्तं यत् संस्कृतं पठामः चेत् अस्माकम् उच्चारणं शुद्धि भवति। पुनः च महोदयः अस्मान् एतदपि प्रेरितवान् यत् वयं कथं संस्कृतस्य प्रचारं कुर्मः। महोदयेन उक्तं यत् यदि अस्माकं गृहे कश्चित् लघु कार्यक्रमः अपि अस्ति चेत् तस्मिन् कार्यक्रमे वयं न्यूनातिन्यूनं 5 वाक्यानि वदामः संस्कृत भाषया अथवा शुभकामनां दद्मः चेत् संस्कृत भाषया दद्मः। यथा इदानीं वयं यस्मिन् आधुनिक युगे जीवामः वस्तुतः अस्माकं वयं तु भारतीयाः। अत्र मातृदेवो भव पितृदेवो भव अस्माकं रक्ते अस्ति। किन्तु तथापि मदर्स डे फादर्स डे तत्सर्वं भवति खलु। तदा मातृदिवसस्य शुभाशया पितृदिवसस्य शुभाशयाः एवं वयम् आङ्ग्लभाषया किमर्थं दद्मः तद् वयं सर्वं संस्कृतभाषया कर्तुं शक्नुमः। अर्थात् वयं केवलम् अवसरं अन्वेषयामः यत् कथम् अवसरं वयं प्राप्स्यामः तदा वयं तस्य अवसरस्य लाभं प्राप्य संस्कृतभाषया कथं प्रचार प्रसारं कुर्मः इति महोदयस्य कथनं। यथा महोदयस्य कथनम् आसीत् अहम् एकया भाषया वक्तुम् इच्छामि। पाठयेम संस्कृतं जगति सर्वमानवान् प्रापयेम भारतं सपदि परम वैभवम् सपदि परम वैभवम्। यदि प्रत्येक व्यक्ति प्रतिदिनं अहर्निशं संस्कृतस्य प्रचार प्रसारं करोति चेत् लघु लघु वाक्यानि वदति चेत् अन्यान् प्रेरयति चेत् कुत्रापि एवं वदामः बहु शीघ्रं तादृशः दिवसः आगच्छति यदा एवमेव वयं केवलं प्रेरयामः न कस्मैचिदपि जनाः स्वयमेव आगत्य अस्माभिः सह संस्कृतेनैव व्यवहरिष्यन्ति इति। अतः अहं तादृश वक्तृभ्यः महोदयेभ्यः राहुल शास्त्री महोदयेभ्यः
भूरि भूरि धन्यवादं विज्ञापयामि। महोदयः पुनः पुनः अस्माकम् एतादृशकार्यक्रमेषु आगच्छन्तु, अस्मान् प्रेरयन्तु, अस्मान् बोधयन्तु च। बहुशः धन्यवादः महोदयेभ्यः। पुनश्च सत्रस्य प्रेरणादायकेभ्यः, अस्मत् संरक्षकेभ्यः, मान्य निर्देशकेभ्यः, विनय श्रीवास्तव महोदयेभ्यः च अहं हार्दं धन्यवादं विज्ञापयामि। पुनश्च संस्थानेन सञ्चालितायाः समग्र संभाषण योजनायाः यः पर्यवेक्षकं करोति तस्मै योजना सर्वेक्षकाय भगवान सिंह चौहान वर्याय हार्दं धन्यवादं विज्ञापयामि। समग्र प्रशिक्षणं येषां नेतृत्वे सम्पाद्यते तादृश प्रशिक्षण प्रमुखेभ्यः सुधीष्ट कुमार मिश्र महोदयेभ्यः हार्दं धन्यवादं विज्ञापयामि। योजना समन्वयने, कक्षा प्रबंधने, प्रशिक्षक प्रबंधने च निरंतरं निरतेभ्यः प्रशिक्षण समन्वयकेभ्यः श्री धीरज मैठाणी, श्री दिव्यरंजनः, सुश्री राधा शर्मा इति एतेभ्यः हार्दं धन्यवादं विज्ञापयामि। सत्र संचालने सहकृतवतेभ्यः अमित सांवेदी, दीपमाला, विष्णु पाठकश्च इति एतेभ्यः हार्दं धन्यवादं विज्ञापयामि। कार्यक्रमस्य यः संचालनं कृतवान् विष्णु पाठक महोदयेभ्यः यः बहु निष्ठया संचालनं कृतवान् तेभ्यः पुनः पुनः धन्यवादं विज्ञापयामि। पुनश्च कार्यक्रमे ये प्रतिभागं कृतवन्तः, स्वस्य प्रतिभा प्रदर्शनं कृतवन्तः तेभ्यः शिक्षार्थिभ्यः, अन्येभ्यः उपस्थितेभ्यः, योजनायाः अस्याः सम्पूर्ण योजनायाः ये प्राणभूताः सन्ति तेभ्यः शिक्षार्थिभ्यः, अन्य सामाजिकेभ्यः च हार्दं धन्यवादं विज्ञापयामि। पुनः पुण्येन एकवारं सर्वेभ्यः धन्यवादं, बहु बहु धन्यवादाः। जयतु संस्कृतं, वदतु भारतम्। धन्यवादः महोदय। धन्यवादः महोदयाय। या सर्वेषां कृते धन्यवादं ज्ञातवती तासां नमो नमः नमो नमः महोदय। सर्वे कृपया म्यूट। हाँ, शांति मंत्र पश्चात समापनं भविष्यति, अतः सर्वे म्यूट भवन्तु कृपया। तासां कृते अहं धन्यवादं विज्ञापयामि। अस्मिन् एव क्रमे शांति मंत्राय अहं शांति मंत्रं प्रस्तौतुमिति। सर्वे भवन्तु सुखिनः, सर्वे सन्तु सर्वे सूचना दानाय अमित सांवेदी महोदयां निवेदयामि, कृपया सूचना प्रददातु इति। हरि ओम, धन्यवादः। तो सूचना एषा अस्ति यत् श्वः आरभ्य अस्माकं कक्षा स्व लिङ्क् अनुसारं भविष्यति। एषा लिङ्क् तु एक टेम्परेरी लिङ्क् आसीत् कार्यक्रमस्य केवलं, तो अतः श्वः आरभ्य सर्वेपि स्व कक्षायामेव गच्छन्तु। अस्तु। पुनः अत्र समूहे अहं तद् रजिस्ट्रेशन् लिङ्क् इति प्रेषितवान् अस्मि, तो तदपि भवन्तः सर्वत्र प्रेषयन्तु, अन्यान् अपि योजयन्तु। रजिस्ट्रेशन्, पञ्जीकरणम् इत्यादिकं यत् किमपि अस्ति तत् सर्वं कारयन्तु। भवताम् एषा कक्षा निःशुल्कं भवति, तो भवन्तः एतत् चिन्तयन्तु यत् भवतां फीस् रूपेण यदस्ति तद् पञ्जीकरणमस्ति। भवन्तः 10 जनान् अवश्यं पञ्जीकरणं कारयन्तु। अस्तु, नमो नमः, धन्यवादः। धन्यवादः महोदय। धन्यवादः। अत्र अस्माभिः भवितव्यं वा? धन्यवादः। सर्वेभ्यो नमो नमो नमः महोदय, सर्वेभ्यो नमो नमः। पुनः नमो नमो महोदय। नमो नमः।
नमो नमः नमो नमः सर्वेभ्यः। प्रशिक्षकः अत्रे भवन्ति वा? यथा दीपमाला जी वदति। एवं कुर्मः, एकवारं समापनं कृत्वा आगच्छामः न, अत्र जना बहवः सन्ति न। एकं हरि ओम्। स्वस्य लिङ्क्